त्वयि विहरणलोले बालजालैः प्रलम्बप्रमथनसविलम्बे धेनवस्वैरचाराः तृणकुतुकनिविष्टाः दूरदूरं चरन्त्यः किमपि विपिनमैषीकाख्यमीशां बभूवुः अनधिगतनिदाघक्रौर्यबृन्दावनान्तात् बहिरिदमुपयाताः काननं धेनवस्ताः तव विरहविषण्णाः ऊष्मलग्रीष्मतापप्रसरविसरदम्भस्याकुला स्तम्भमापुः तदनु सहसहायैः दूरमन्विष्य शौरे गलितसरणिमुञ्जारण्यसञ्जातखेदं पशुकुलमभिवीक्ष्य क्षिप्रमानेतुमारात् त्वयि गतवतिः सर्वतोऽग्निर्जृम्भे सकलहरितिदीप्ते घोरभाङ्कारभीमे शिखिनि विहतमार्का अर्धदग्धा इवार्ताः अहह भुवनबन्धो पाहि पाहीति सर्वे शरणमुपगतास्त्वां तापहर्तारमेकम् अलमलमतिभीत्या सर्वतो मीलयध्वं दृशमिति तव वाचा मीलिताक्षेषु तेषु क्वनु दवदहनोऽसौ कुत्र मुञ्जाटवीसा सपदि ववृतिरेते हन्त भाण्डीरदेशे जय जय तव माया केयमीशेति तेषां नुतिभिरुदितहासो बद्धनानाविलासः पुनरपि विपिनान्ते प्राचरः पाटलादिप्रसवनिकरमात्रग्राह्यघर्मानुभावे त्वयि विमुखमिवोच्चैः तापभारं वहन्तं तव भजन वदन्तः पङ्कमुच्छोषयन्तं तव भुजवदुदञ्चद् भूरितेजप्रवाहं तपसमयमनैषीः यामुनेषु स्थलेषु तदनु जलदजालैः त्वद्वपुस्तुल्यभाभिः विकसदमलविद्युत्पीतवासो विलासैः सकलभुवनभाजां हर्षदां वर्षवेलां क्षितिधरकुहरेषु स्वैरवासी व्यनैषीः कुहरतलनिविष्टं त्वां गरिष्ठं गिरीन्द्रः शिखिकुलनवकेकाकुभिस्तोत्रकारी स्फुटकुटज कदम्बस्तोमपुष्पाञ्जलिं च प्रविदधनुभेजे देवगोवर्धनोऽसौ अथ शरदमुपेतां तां भवद्भक्तचेतो विमलसलिलपोरां मानयन् काननेषु तृणममलवनान्ते चारु सञ्चारयन् गाः पवनपुरपते त्वं देहि मे देहसौख्यम्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते। सर्वं श्रीकृष्णार्पणमस्तु। सर्वे जना सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु।